महालक्ष्मीष्टकस्तोत्रम् नमस्ते सुमहामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवि महालक्ष्मीनमोऽस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमोते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरि योगग्नेयोगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्महारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोऽस्तु ते पद्मासनस्तिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातः महालक्ष्मीनमोऽस्तुते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगस्थिते जगन्मातः महालक्ष्मीनमोऽस्तु ते महालक्ष्म्यश्च तम् स्तोत्रम् यः पठेद्भक्तिमा नरः सर्वसिद्धिमवाप्नोति राज्यम् प्राप्नोति सर्वदा एककाले पठे नित्यम् महापापविनाशनम् द्विकालम् यः पठे नित्यम् धनधान्यसमन्वितः त्रिकालम् यः पठे नित्यम् महाशत्रुविनाशनम् महालक्ष्मीर्भवे नित्यम् प्रसन्नवरदा शुभा